ओम श्री गुरुभ्यो नमः। हरि ओम। आगमार्थं तु देवानांगमनार्थं दुरक्षतां गुरुघण्टारण्यं देवताह्वानलाञ्छनम् एष रक्षोः श्रीमान् सर्वानुविनाशनः अनेन घण्टां गतवानजेतामरोहरं देहो देवालयः प्रोक्तो दियो देवस्नाशनः विजयज्ञानमाद्यं सोम भावेन पुरजेत उत्तप्तमाचलकाञ्जलेर्वचिरं तुङ्गाङ्गरङ्गस्थलं शुद्धस्फाटिकवित्तिका विलसति स्तम्भैश्च हैवीषुवैः द्वारैश्चामरत्तराजकृते शोभामहीमण्डितैः तत्रान्यैरवचित्रशङ्खधवनैः प्रोद्भासते स्वस्तिः मुक्ताजालविलम्ब्रमण्टपयुधैश्रेष्ठरूपानकैः नानारत्नविर्मितैश्च कलशैरत्तन्तरोभावकं माणिक्योज्ज्वलदीपदीप्तृजते लक्ष्मीविलासात्मनं ध्यायेन्मण्टपमर्तनेषु कलशे एवं साधकः मण्टपं ध्यात्वा द्वारपालकपूजां करिष्ये। ओम पूर्वद्वारे द्वारश्रीमः धात्रेर्मविधात्रेर्मः दक्षिणद्वारे द्वारश्रीमः दण्डार्मः प्रदण्डार्मः पश्चिमद्वारे द्वारश्रीमः जजार्मः विजयार्मः उत्तरद्वारे द्वारश्रीमः शङ्खनिधजैर्मः पुष्पनिधजैर्मः द्वारपालकपूजां समर्पयामि। ओम ह्रीं परमात्माद्यशेन गुरुपारम्यक्रमेण स्वगुरुपादां पुरं यावत्ताप्नोमि आसनं तस्य पृथिव्याः मेरुपृष्ठऋषिः सुतलं छन्दः पूर्वोदिता आधारशक्तिगमनादनाय नमः पृथ्व्या ददालोकादेवित्वमुष्णादृता पञ्चधारयवान् देवी पवित्रं गुरुरासनं कूर्मासनाय नमः। अपसर्पन्तु ते भूता ये भूता भूमि संस्थिताः ये भूता विघ्नहर्तारस्ते नृशन्तुर्वाद्यना तीक्ष्णदमश्रमः आकाजा कृत्वान्तदहरोपमा भैरवाय नमस्तुभ्यमनुज्ञां धातोर्हसि अवक्रान्तभूतात्या सर्वे ते भूमिभारकाः सर्वेषां विरोधेन ब्रह्मकर्मसमारभे। ॐ क्षं रं लं यं अस्त्राय फल ओम गुरुभ्यो नमः। गंगणपतये नमः। दुर्गायै नमः। क्षं क्षेत्रमालाय नमः। सरस्वती नमः। परमात्मने नमः। प्रणवस्य परब्रह्म ऋषिः देवी गायत्री छन्दः परब्रह्म परमात्मा देवता प्राणायामे विनियोगः। ओम भूः ओम भुवः ओम सुवः ओम महः ओम जलन्तवः ओम सत्याम्। ओम आपोज्योतिर्गोपदं ब्रह्मभूद्भुवस्वरोम ओम नमो नारायणाय। गंगाद्यासपतीर्थास्निहिता सन्तु श्रीगंगे श्रीभागीरथी तच्छञ्जोरावणीभयगारुण्यज्ञाजागारुण्यज्ञप्रतिगैः स्वस्तिरस्मः स्वस्तिर्मारुणेभ्यः ऊर्ध्वन्दिगारुभयष्टमिन्नोत्तरे शञ्चतुष्पदे। ॐ शान्तिश्शान्तिश्शान्तिः। आत्मशरीररुद्रस्तु गङ्गे च वने चैव गोदावरी सरस्वती नर्मदे सिन्धु कावेरी जले सन्निधिं कुरु कलशदेवताभ्यो नमः। ध्यान आवाहन पूजा समर्पयामि। ॐ स्वदक्षिणदिग्भागे भूमौ चतुरस्रमण्डलं कृत्वा व्यापकमण्डलाय नमः इति सम्पूज्य प्रक्षालितमाधारमुषिन्निधाय ॐ ॐ ॐ इति प्रणवेन जलमापूर्य शङ्खाय नमः चक्राय नमः क्षं ऋषीभवाठम् अमृते भव शङ्खं चन्द्रार्कटयुवत्यं मध्ये वरुणदेवता पृष्ठे प्रजापतिस्तत्र अग्रे गङ्गा सरस्वती पाञ्चजन्याय विद्महे पद्मगर्भाय धीमहि तन्नः शङ्खः प्रचोदयात् पाञ्चजन्याय विद्महे पद्मगर्भाय धीमहि तन्नः शङ्खः प्रचोदयात् पाञ्चजन्याय विद्महे पद्मगर्भाय धीमहि तन्नः शङ्खः प्रचोदयात् त्रैलोक्यां यानि तीर्थानि वासुदेवस्यार्जया शङ्खे तिष्ठन्ति राजेन्द्रा तस्मात् शङ्खं प्रपूजयेत् त्वम्पुरा सागरोत्पन्नो विष्णुना वेदचक्रे गर्भादेवानि नारीणां विषीद्यन्ते सहस्रदा धवनादेन पाताले पाञ्चजन्यनमोऽस्ते विलय्यान्ति पापानि भवद्भास्कोरजे दर्शनानि शङ्खस्य किं पुरस्प्रथने ऋतौ नत्वानि शङ्करे कृत्वान्तरे रविर्वैष्णवी स्नापयति गोविन्दं तस्य मण्डपन्तकं शङ्खतीर्थं कलशोदकेन निक्षिप्य देवस्य मूर्ध्निस्त्रिः प्रोक्ष्य पूजोपकरणं सम्प्रोक्ष्य आत्मां प्रोक्ष्य शङ्खमध्ये सन्तोषं भारतं केशवोपरि अङ्गलग्नमनुष्याणां ब्रह्महत्यायुधं दहेत्। आत्मने नमः अन्तरात्मने परमात्मने नमः पुष्पाक्षतदूपरि नमस्कारात् गोपिनापूजा समर्पयामि। भूदीपदेविरूपस्त्वं कर्मसाख्ये विघ्नकृते यावत् कर्मसमाप्तस्यात्मात्मं सुस्थिरो भव दीपाधारचन्द्राय नमः। महालक्ष्मी नमः षोडशोपचारपूजा समर्पयामि। ओम करिष्यमाणकर्मणः निर्विघ्नैर्परिमाप्त्यर्थं श्रीमहागणपतिप्रसादसिद्ध्यर्थं महागणपतिपूजां करिष्ये। स्तेरूपाक्षरां गृहीत्वा गणपतिं ध्यायेत्। ओम गणानां त्वा गणपतिं भवामहे कविं कवीरमुपमश्रवस्त्वं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदा आनश्रृण्वन्नोतिरश्रीधानम्। ओम भूः गणपतिमावाह्यामि ओम भुवः गणपतिमावाह्यामि ओम सुवः गणपतिमावाह्यामि ओम भूर्भुवस्वः श्रीमहागणपतिम् आवाह्यामि। आवाहितमहागणपतये नमः। ध्यायामि ध्यानं समर्पयामि। आवाहयामि आसनं समर्पयामि। पादारविन्दोः पाद्यं समर्पयामि। हस्तयोः अर्घ्यमर्घ्यं समर्पयामि। मुखे आचमनीयमाचमनीं समर्पयामि। स्नानं समर्पयामि। वस्त्रं समर्पयामि। उपवीतं समर्पयामि। आभरणं समर्पयामि। गन्धपुष्पाक्षतां समर्पयामि। पूजां करिष्ये। ओम सुमुखाय नमः। एकदन्ताय नमः। कपिलाय नमः। गजकर्णकाय नमः। लम्बोदराय नमः। विकटाय नमः। विघ्नराजाय नमः।
गणाधिपाय नमः धूम्रकेतवे नमः गणाध्यक्षाय नमः फालचन्द्राय नमः गजाननाय नमः महागणपतये नमः द्वादशनामपूजां समर्पयामि धूपमाघ्रापयामि वनस्पतिरसोत्पन्नो गन्धाढ्यो धूपोत्तमः आघ्नेय सर्वदेवानां धूपोऽयं प्रतिगृह्यतां धूपमाघ्रापयामि धूरसि धूरुधूर्वन्तन्तं धूर्विदं यन्धूर्वापस्तं देवानावसृतमं प्रप्रजमं देवभूतमवस्तमसि हविर्धानन्दकं हुत्वा धूपमाघ्रापयामि साध्यं त्रिवत्संयुक्तं बन्धिता योजितं वजा दीपं ग्रहाणदेवेश त्रैलोक्यमिरावः दीपं दर्शयामि नैवेद्यार्थे विश्वामित्रऋषिः गायत्रीच्छन्दस्वितानैवता तच्छब्दवरयन्मर्गोरयस्मीमिः धियो योरः प्रचोदयात् अमृते भव सत्यं त्वत्तेन प्रशंसामि महागणपतये नमः नैवेद्यार्थेयं लाजकुटञ्च महानैवेद्यं निवेदयामि तत्सदवस्तु अमृतोपस्मृति स्वाहा ओम प्राणाय स्वाहा उपपानाय स्वाहा ज्ञानाय स्वाहा ज्ञानाय स्वाहा स्वानाय स्वाहा ब्रह्मणे स्वाहा कृपया प्ररक्षितां देवभ्यमतपानीं समर्पयामि समर्पित लाजकुटञ्च महानैवेद्यं विसर्जयामि तृप्तिरस्तु नीराजनार्थपुष्पाक्षरां समर्पयामि सकलाराधनैस्वर्तमस्तु ओम क्षेत्रस्याधिपतिं प्रार्थयेत् ओम क्षेत्रस्य वचनाव्यगं हितेनेव जनांसि गामश्वं पोषजित्वादरोणातीर्षे क्षेत्रवानाय नमः वास्तुरुढाय नमः प्रार्थनां समर्पयामि ओम सुमुखश्चैकदन्तश्चाकविलो गजगन्नकः लम्बोदश्चविकटो विघ्नारोगणाधिपः धूम्रकेतुर्गणाध्यक्षः पालचन्द्रोगजानकः द्वादशीतानि नामानि शृणुयानपि विद्यारम्भे बाहेर्प्रवेशेर्गमे तथा संग्रामे सर्वकार्येषु विघ्नस्तत्रिणायते शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनो ध्यायेत् सर्वविघ्नोपशान्तरे ओम स्वस्ति श्रीकृष्णकृष्णाद्य भगवतो महापुरुषस्य वासुदेवस्य विष्णोराज्ञज प्रवर्तमानस्य अद्यब्रह्मणः द्वितीयपरार्धे श्वेतवराहकल्पे वैवस्वतमन्वन्तरे कलियुगे प्रथमपादे ब्रह्मोदीपे भारतवर्षे भरतखण्डे महावेणोदक्षिणे पार्श्वे गोदावर्याः गोकर्णमण्डले शालिवाहनवर्षे बौद्धावतारे अस्मिन् वर्तमाने व्यावहारिके प्रभमादिषष्ठिसंवत्सराणां मध्ये क्रोधिनामवत्सरस्य उत्तरायणे ग्रीष्मऋतौ ज्येष्ठमासे शुक्लपक्षे अद्य अष्टम्यां तिथौ भार्गवासरयुक्तायां शुभमानशुभयोग शुभनक्षत्रयुक्तायाम् एवं गुणविशेषणविशिष्टायां शुभतिथौ यजमान्याः रेवती नक्षत्रे मीनराशौ जातायाः देवकीयं भट् नामधेयनाम्याः यरेग्रहाः हृष्टस्थानगतादीनां ग्रहाणां शुभैकादस्थानवनावत्यर्थं पूर्वाषाढानक्षत्रे धनुराशौ जातायाः बलरामशर्मणः यरेग्रहाः हृष्टस्थानगतादीनां ग्रहाणां शुभैकादस्थानवनावत्यर्थम् अश्विनीनक्षत्रे मेषराशौ जातस्य चेतन्नामधेयस्य धनिष्ठानक्षत्रे कुम्भराशौ जातायाः ग्रहित कुन्दरनामधेयस्य भरणीनक्षत्रे मेषराशौ जातस्य सुजातानाम्याः कृत्तिकानक्षत्रे मेषराशौ जातायाः आनन्दकुट्टिशेट्टिनामधेयस्य आर्द्रानक्षत्रे मिथुनराशौ जातस्य निखिलशेट्टिनामधेयस्य आश्लेषानक्षत्रे कर्काटकराशौ जातस्य कृष्णमूर्तिप्रियन्नामधेयस्य सर्वेषां सहकुटुम्बानां क्षेमस्थैर्यवैद्यपदारोग्य ऐश्वर्याभिवृद्ध्यर्थं धर्मार्थकाममोक्षाख्य चतुर्विधफलपुरुषार्थसिद्ध्यर्थं समस्तविधसौभाग्यप्राप्त्यर्थं सर्वेषाम् आस्तिकभक्तमहाजनानां सपुत्रः पुत्रिकयोः सभ्रातृकयोः साश्रितबन्धुजनवर्गयोश्च जन्माभ्यासात् जन्मप्रभृति एतत्क्षणपर्यन्तं बाल्ये वैदिकौमारे यौवने वार्धकेषु व्याघ्रस्वप्रसृत्यवस्थासु मनोवाक्कायकर्मेन्द्रियज्ञानेन्द्रियव्यापारैः कामक्रोधलोभमोहमदमात्सर्यादिभिः सम्भावितानाम् अस्मिन् जन्मनि पूर्वजन्मजन्मान्तरेषु च ब्रह्महत्यासुरापानस्वर्णस्तेजगुरुतत्त्वगमन उद्भूतानां समरूपपातकानां निक्षिप्तायाः शरणागतायाः प्रव्राजितायाः संसर्गनिमित्तानाम् असत्प्रतिग्रह वृक्षच्छेदधान्यरोप्य परुष्पेय शूद्रप्रेष्यत्व अन्तहीनसख्य सुतत्यागधारविक्रय मातृद्रोह पितृद्रोह गुरुद्रोह स्वामिद्रोह कृतघ्नत्व निष्ठुरभाषण क्षेत्रहरणादि आदतायित्वदोषपरिहारार्थं दत्तापहरण प्रेष्यत्व विघातन परवञ्चन परनिन्दन परधन परदारापहरण मांसादि निषिद्धभक्षणनिमित्तानां गार्हस्थ्य पञ्चमहायज्ञादि अकरणनिमित्तानां महापातकानां अतिपातकानां उपपातकानां समपातकानां
संकलीकरणानां मलिनीकरणानाम् अपात्रीकरणानां जातिभ्रंशकरणानां प्रकीर्णकानां जाग्रतः सकृत्कृतानाम् अज्ञानतश्च अभ्यस्तानां निरन्तराभ्यस्तानां चिरकालाभ्यस्तानाम् एवं नवानां नवविधानां बहूनां बहुविधानां सर्वेषां पापानाम् अपनोदनार्थं महादेवादीनां प्रसारसिद्ध्यर्थम् आदित्यात्मकश्रीरुद्रप्रसारसिद्ध्यर्थं शरीरे वर्तमानवर्तिष्यमाणसमस्तरोगपीडापरिहारद्वारा क्षिप्र आरोग्यसिद्ध्यर्थम् इष्टदेवता कुलदेवता प्रसादसिद्ध्यर्थं प्रसादेन करिष्यमाणकर्मणः अतिशयफलसिद्ध्यर्थं परेःकृता क्रियमाणकरिष्यमाण सकलमन्त्रतन्त्रयन्त्रौषधविषडूर्णप्रयोग कृत्याजनित सकल उपद्रवशान्त्यर्थम् आध्यात्मिक आदिदैविक आदिभौतिकनवनवजनित तापत्रयनिवृत्त्यर्थं गृहे वसतां विपदां चतुष्पदां च नैरोग्यशतायुष्यसिद्ध्यर्थं पुत्रपौत्रधनधान्य तेजोलक्ष्म्यादि सकलसम्पत्समृद्ध्यर्थं श्रीबसवेश्वरक्षेत्रे सान्निध्याभिवृद्धिपूर्वक नित्योत्सव पक्षोत्सव मासोत्सव संवत्सरोत्सवादीनां दिने दिने अभिवृद्ध्यर्थं क्षेत्रे जीर्णोद्धारकार्यः निर्विघ्नेन प्रथमाप्त्यर्थं श्रीबसवेश्वरस्य पूर्ण अनुग्रहप्रसारसिद्ध्यर्थं श्रीपरमेश्वरप्रीत्यर्थम् आचार्यद्वारा अतिरुद्रमहायागमहाप्रायश्चित्तमङ्गलशिवाराधनं कर्म करिष्ये। ॐ भद्रं कर्णेभिः शृणुयामदेवाः भद्रं पश्येमाक्षभिर्जत्राः स्थिरैरङ्गैस्तुष्टुवागुंसस्तनूभिः व्यशेमदेवहितं यदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु। ॐ शान्तिः शान्तिः शान्तिः। ॐ लं नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं भर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं कृतं वच्मि सत्यं वच्मि अवत्वं वाम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानोचानवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्त्वो जायते सर्वं जगदिदं तत्तस्तिष्ठति सर्वं जगदिदं त्वयिलजमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नवः त्वं चत्वारिमा आक्वराणि त्वं गुणत्रयातीतः त्वमवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारे स्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वमिन्द्रस्त्वमग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मा भूर्भुवस्सु परों गणाधीं पूर्वमुच्चार्य वर्णादीं स्तदन्तरम् अनुस्वारः परतरः अर्धे इन्दुलसितं तारेण रुद्धम् एतत्तवमनुस्वरूपं जकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्तरूपं बिन्दुरुत्तररूपं नादस्सन्धानं सगुंहितासन्धिः सैषा गणेशविद्या गणकर्षिः विसर्गायत्रैच्छन्दः श्रीमन्महागणपतिर्देवता। ॐ गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तमासतं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकं विनन्द एवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात्तरम् एवं ध्यायतिजो नित्यं सजोगी योगिनां वरः। नमो प्रातपतये नमो गणपतये नमः प्रमथपतये नमस्तेऽस्तु लम्बोदराजीकरन्ताय विघ्ननाशने शिवसुताय श्रीवरदमूर्तये नमः। ॐ शान्तिः शान्तिः शान्तिः। ॐ नमो हिरण्यबाहवे सेनान्ये दिशां च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः स्वस्तिन्दरादित्यजीवते पथीनां पतये नमो नमो
बभ्रुषादभिव्याधिनेन्नानां पतजे नमो नमो हरिकेशायोपवीतिने पुष्टानां पतजे नमो नमो भवस्य हेत्रीजगतां पतजे नमो नमो रुद्राजाविने क्षेत्राणां पतजे नमो नमः सूताजाहञ्जायवनानां पतजे नमो नमो रोहिताय पतजे वृक्षाणां पतजे नमो नमो मन्त्रिणे पाणिजातकक्षाणां पतजे नमो नमो भवन्तजे मारिवस्करायुषधीनां पतजे नमो नमः उच्चैर्घोषाया क्रन्दजते वृक्षीणां पतजे नमो नमः कृष्णमीतायुधावते सत्त्वनां पतजे नमः नमः सहमानाय व्याधिनः व्याधिनीनां पतजे नमो नमः कुकुमाय निषङ्गिणे स्नेनानां पतजे नमो नमो निषङ्गिण इषुधिपते तस्कनानां पतजे नमो नमो वञ्चते परिवञ्चते स्नायूनां पतजे नमो नमो निचेरवे परिचराजान्यानां पतजे नमो नमः स्रकाविभ्यो जिघागुं सद्भ्यो मष्टानां पतजे नमो नमो शिवद्भ्यो नक्तञ्जरद्धप्रगन्तानां पतजे नमो नमः उष्णीषिणे गिरिचराजकुलुञ्चानां पतजे नमो नमः इषवद्भ्यो नमो नमः आतन्मानेभ्यः प्रतिदधानेभ्यश्च वो नमो नमः आयच्छद्भ्यो विसृजद्भ्यश्च नमो नमो नमोऽस्मद्भ्यो वो नमो नमः आसीनेभ्यश्च दानेभ्यश्च वो नमो नमः स्वपद्भ्यो जाग्रद्भ्यश्च वो नमो नमस्तिष्ठद्भ्यो धावद्भ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमो अश्वेभ्योऽश्वपतिभ्यश्च वो नमः नमः आव्याधिनीभ्यो युध्यन्तीभ्यश्च वो नमो नमः उगणाभ्यस्त्रगम्भरीभ्यश्च वो नमो नमो गुच्छेभ्यो गुच्छपतिभ्यश्च वो नमो नमो घ्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो महद्भ्यक्षुल्लकेभ्यश्च वो नमो रथिभ्योऽर्थेभ्यश्च वो नमो अर्थेभ्यो रथपतिभ्यश्च वो नमो नमः सेनाभ्यश्च वो नमो नमः क्षत्रभ्यः सङ्ग्रहेतृभ्यश्च वो नमो नमस्तक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यश्च संवारेभ्यश्च वो नमो नमः पुञ्जिष्टेभ्यो निषादेभ्यश्च वो नमो नमः इषुकृभ्यो दन्नकृद्भ्यश्च वो नमो मृगरुभ्यश्च महिभ्यश्च वो नमो नमश्चभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च श्रीकण्ठाय च नमः कवर्धिने च विद्युत्तकेदाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च शुभिविष्टाय च नमो मीधुत्तमाय च नमो ह्रस्वाय च वामनाय च नमो वृषते च वृषीयसे च नमो वृद्धाय च संवृद्धने च नमो अग्रिजाय च प्रथमाय च नमः आशवे चादिराय च नमः शीघ्रजाय च शीभ्याय च नमः ऊर्व्याय नामस्तन्याय च नमः स्रोतस्याय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च अपगर्भाय च नमो जघन्याय च बुद्धिजाय च नमः सोऽभ्याय च प्रतिशल्याय च मोयाम्याय च क्षेम्याय च नमः उर्वर्याय च खल्याय च नमः श्लोक्याय नावसान्याय च नमो वल्याय च शिक्षाय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुषेणाय च आशुरथाय च नमः शूराय चावभिन्दते च नमो ब्रह्मिणे च वरुधिने च नमो बिम्बिने च कवचने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च नमो धृष्णवे च प्रवृषाय च नमो दूताय च प्रहिताय च नमो निषङ्गिणे च प्रतिमते च नमः तीक्ष्णे च वेचायुधने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च पथ्याय च नमः कात्याय च नीत्याय च नमः सूद्याय च सरस्याय च नमो आद्याय च मेघन्ताय च नमः कूप्याय च वृत्याय च नमो वर्ष्याय च वर्ष्याय च नमो मेघ्याय च विद्युत्याय च नमः एभ्यजाय च तप्याय च नमो वात्याय च रेश्मिनाय च नमो वास्तव्याय च नमास्तुपाय च नमः सोमाय च रुद्राय च नमः ताम्राय च अरुणाय च नमः शङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रेवधाय च दूरेवधाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्काराय नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमस्तीर्थ्याय च कौल्याय च नमः पार्याय च आर्याय च नमः प्रतरणाय चोत्तरणाय च नमः आतार्याय च आद्याय च नमः षष्ट्याय च फेन्याय च नमः सिगत्याय च प्रवाह्याय च नमः इरण्याय च प्रपथ्याय च नमः किंशिलाय च क्षरणाय च नमः कवर्धिने च पुरस्तजे च नमो गोष्ठ्याय च गृह्याय च नमस्तल्प्याय च गेह्याय च नमः कात्याय च गह्वरेष्ठाय च नमो अश्रदव्याय च निवेष्ठ्याय च नमः पागं सुव्याय च रजस्याय च नमः शुष्क्याय च हरित्याय च नमो लोप्याय च ओर्प्याय च नमः ऊर्व्याय च
सूर्याय च नमः पन्याय च पर्णसद्याय च नमोपपुरमाणाय च भिक्षते च नम आख्यते च प्रक्षिते नमो वक्षिकेभ्यो देवानाभ्यो नमो क्षीणकेभ्यो नमो चिन्मत्केभ्यो नम आनन्दतेभ्यो नम आमीवत्केभ्यः ॐ शान्तिः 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 ॐ सहस्राणि सहस्रनामाहुतोस्तव हेतुतः तासामीशानो भगवः पराजीनामुखाकृति ॐ भूर्भुवस्सुरों श्रीसाम्बसदाशिवनाम आवाहयामि आवाहित साम्बसदाशिवनाय नमः ध्यायामि ध्यानं समर्पयामि आवाहयामि आसनं समर्पयामि पादाग्नियोः अर्घ्यं समर्पयामि स्तयोः अर्घ्यमर्घ्यं समर्पयामि मुखे आचमनीयमाचमनीयं समर्पयामि स्नानं करिष्ये ॐ नमो भगवते रुद्राय हरिः ॐ नमस्ते अस्तु नमस्ते रुद्रमन्यभवतो दैशभे नमः नमस्ते अस्तु सन्मने बाहुभ्यां तदे नमः यात इषु शिवतमा शिवं बभूवते धनुः शिवा शरद्या यात वसजानो रुद्रमणया याते रुद्रशिवा तनूर्होरापापगासिनी तजानस्तनुवासन्तमजा गिरिशं ताभिताकशीः यामिषं गिरिशन्त हस्ते बपर्षस्तवे शिवाङ्गिरित्रदां कुर्माहिं श्रीः पुरुषं जगत् शिवेन वचसा त्वा गिरिशाच्छावदामसि यथा नः सर्वमिज्जगतयक्ष्मकं सुमनाहसत् अध्यबोधदधिभक्ता प्रथमो नैव्योऽभिषक् अहेयश्च सर्वा अन्नं भजन् सर्वाश्चदारुधान्यः असौ यस्ताम्रो अरुण उत भद्रसुमङ्गलः ये देवागं रुद्राभितो दिक्षुषिताः सहस्रशो वैशाखं हेण ईमहे असौ यो प्रसत्पतिनीलग्रीवो विलोहितः उतैनं गोपा अदर्शन्नदर्शन्नदहार्यः उतैनं विश्वाभूता विदधुष्टो विनयातिनः नमो अस्तुनीलग्रीवाय सहस्राख्याय ईरुषे अथोजे अस्य सत्त्वादोहन्तेभ्यो नमः प्रमुञ्चधन्वस्वभुजोदात्मजोद्यां याश्चते हस्त इषवः पदाता भगवोप अवतत्यधनुष्वकं सहस्राक्षरते शुभे निशीर्य शल्यातां मुखा शिरोरस्मना भव विद्यं धरुक्कवर्तिरोषल्यो मानवागं उत अनेकन्दस्येकव आपुरस्य निसङ्गतिः याते हेतर्मेरुष्टवहस्ते भूवते नमः प्रजात्मान विश्वतस्त्वमलक्ष्मणा परिभुजा नमस्ते स्वाय भाजानाथनाय विष्णवे उभाभ्यां तदे नमो बाहुभ्यां तव सन्दने परिते चन्द्रो हेतरस्मान् वृणक्त्व विश्वतः अथोज इषुधिस्तभारे अस्मन्निषेहितं शम्भवे नमः नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय सर्वेश्वराय सदाशिवाय शङ्कराय मृत्युञ्जयाय श्रीमन्महादेवाय नमः नमो हिरण्यवाहवे सेनान्ये दिशाञ्जप्रदे नमो नमोक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमस्तस्मिञ्जराय कृषीपते पक्षीणां पतये नमो नमो बभ्रषादिव्याधिनेन्द्राणां पतये नमो नमो हरिकेशायोपविधने कृष्णानां पतये नमो नमो भवस्य हेत्ये जगतां पतये नमो नमो रुद्राजात्माविने क्षेत्राणां पतये नमो नमः सूताजाहञ्चायवनानां पतये नमो नमो रोहिताजस्थवरदे रक्षाणां पतये नमो नमो पुत्रणे पाणिनारक्षाणां पतये नमो नमो भुवन्तदेवादिवस्त्रायुहरीणां पतये नमो नमः उच्चैर्घोषाय क्रन्दजदेवक्तीनां पतये नमो नमः नवीतायुधास्तनां पतये नमः नमः सहमानाय व्याधिन आव्याधिनीनां पतये नमो नमः चकुभाय निशङ्किणे स्तेनानां पतये नमो नमो निशङ्किणे सुधपते दुष्कराणां पतये नमो नमो वञ्चते परिवञ्चते स्नायूनां पतये नमो नमो निचेर्पे परितरायाज्ञानां पतये नमो नमः स्त्रिकाभिभ्यो जिहागं शुभोत्तरां पतये नमो नमो शिवभ्यो नक्कन्दरद्भ्यस्त्रगन्धानां पतये नमो नमः स्नीषणे कृतराजपञ्चानां पतये नमो नमः ईशुवद्भ्यो दन्वाभिभ्यस्तवो नमो नमः आदन्वारेभ्यः प्रतिदधानेभ्यस्तवो नमो नमः आदिच्छद्भ्यो त्रिस्वजद्भ्यस्तवो नमो नमः स्यद्भोज्यद्भ्यस्तवो नमो नमः आसीनेभ्यस्तदानेभ्यस्तवो नमो नमः सुभद्भ्यो जाग्रद्भ्यश्च ओ नमो नमस्तिष्ठद्भ्यो धावद्भ्यस्तवो नमो नमः समाभ्यस्वामरिभ्यश्च ओ नमो नमो अश्वेभ्यो अश्वपतिभ्यस्तवो नमः नमः आव्याधिनीभ्यो विद्यन्तेभ्यस्तवो नमो नमो उगणाभ्यस्त्रगंहतेभ्यस्तवो नमो नमो वृक्षेभ्यो वृक्षपतिभ्यस्तवो नमो नमो व्रातेभ्यो व्रातपतिभ्यस्तवो नमो नमो गणेभ्यो गणपतिभ्यस्तवो नमो नमो रूपेभ्यो विश्वरूपेभ्यस्तवो नमो नमो महद्भ्यः क्षुल्लकेभ्यस्तवो नमो नमो ऋषिभ्यो ऋषेभ्यस्तवो नमो नमो ऋषेभ्यो रथपतिभ्यस्तवो नमो नमः सेनाभ्यस्तेनाभ्यस्तवो नमो नमः क्षत्रभ्यस्सङ्ग्रहेतुभ्यश्च ओ नमो नमः सक्षभ्यो रथकारेभ्यस्तवो नमो नमः कुलालेभ्यः कर्मारेभ्यस्तवो नमो नमः पुञ्जिष्टेभ्यो विषादेभ्यस्तवो नमो नमः इषुभ्यो
धन्वगर्भ्यस्तवो नमो नमो वृषभ्यस्मनिभ्यस्तवो नमो नमः श्वभ्यस्तवदिभ्यस्तवो नमः नमो भवाय च रुद्राय च नमः शिवाय च पशुपतये नमो नीलग्रीवाय च श्रीकण्ठाय च नमः कवर्धने तद्युक्तकेनाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च शिविष्टाय च नमो मीष्टमाय च यशेषपदे नमो अक्षस्वाय च वामनाय च नमो बृहते च वृषीयसे नमो वृद्धाय च संवर्धने च नमो अग्निजाय च प्रथमाय च नमः आसवेताजिनाय च नमः शीघ्रजाय च शीघ्राय च नमः ऊर्व्याय च वस्तुञ्जाय च नमः स्रोतस्याय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च वरदाय च नमो मध्यमाय च वृद्धाय च नमो जघन्याय च बुद्ध्याय च नमः सोऽभ्याय च प्रत्वर्याय च नमो याम्याय च क्षेम्याय च नमः उर्वर्याय च खल्याय च नमः श्लोक्याय च वधान्याय च नमो ज्ञाय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुषेणाय च आशुरथाय च नमः शूराय च वभिन्दते च नमो ब्रह्मणे च वरोधिने च नमो बिल्विने च कवचने च नमः श्रुताय च श्रुतसेनाय च नमो दन्दुभ्याय च हन्याय च नमो धृष्णवे च प्रमृषाय च नमो दूताय च प्रहिताय च नमो निषङ्गिणे च शुनिमते च नमः श्रेक्ष्णे च वेदायुने च नमः स्वायुधाय च सुधन्वने च नमः स्तुत्याय च वध्याय च नमः कात्याय च नेत्याय च नमः स्तूत्याय च सरस्याय च नमो नाद्याय च वैषन्ताय च नमः कूप्याय च वृत्याय च नमो वृषाय च वृष्याय च नमो मेघ्याय च विद्युत्याय च नमः ईर्ध्वजाय च रुप्याय च नमो मात्याय च वेश्मिनाय च नमो वास्तव्याय च वास्तुवाय च नमः सोमाय च रुद्राय च नमः ताम्राय च अरुणाय च नमः शृङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रेवधाय च दूरे वधाय च नमो हन्त्रे च हनीसे च नमो क्षेभ्यो हरिकेशेभ्यो नमः ताराय नमः शम्भवे च योभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः सेव्याय च कूल्याय च नमः पार्याय च भार्याय च नमः पुत्रनाय च पौत्रनाय च नमः आदार्याय च आद्याय च नमः शुक्याय च भेन्याय च नमः सिगत्याय च प्रवाक्याय च नमः हिरण्याय च प्रबुद्ध्याय च नमः किगंहिलाय च क्षरणाय च नमः कवर्धने च पुरस्तये च नमो गोष्ठ्याय च गृह्याय च नमस्तव्याय च गेह्याय च नमः कात्याय च गह्वरेष्ठाय च नमो अहृदयाय च निवेष्ठाय च नमः पाकं हृद्याय च रजस्याय च नमः शुक्याय च हृद्याय च नमो लोप्याय च रोप्याय च नमः ऊर्व्याय च सूर्म्याय च नमः पर्ण्याय च वर्णहृद्याय च नमो प्रमाणाय च विघ्नते च नमः आक्षिरते च प्रक्षिरते नमो किरिकेभ्यो एवानागमृतेभ्यो नमो क्षीरकेभ्यो नमो गन्मत्केभ्यो नमः आनगतेभ्यो नमः आमीर्केभ्यः द्रापे अन्धसस्पते दरिद्रं नीरलोष्टा येषां पुरुषाणाम् येषां पशूनाम् अभेर्मारोमो येषां किञ्चनामुरे याते रुद्रशिवात्रो शिवा विश्वाः भेषति शिवा रुद्रस्तभेर्दीर्घानोरजीवसे इमां रुद्राय तपसे रुद्रे क्षरदीनाय प्रभरामहे वदिं यथा नश्यमसद्वरे ततुष्पदे विष्णुं पुष्टङ्ग्रामे अस्मिन्नातुरं मृडानो रुद्रोतनो मे स्कृतक्षेद्वीराय नमसाविधेवते यच्छन्दजोष्टमरुडाय ते पिता ततश्चापतवरुद्रपणीतौ मानो भान्तबुधमानो अर्भकं मानो क्षन्दबुधमानुक्षितं मानो बुधे पितरम्बोधमातरं विजयमानस्तनवो रुद्ररीरिषः मानस्तोकेतन जयमान आयुषिमानो घोषमानश्मेश्वरीरिषः वीरान्मानो रुद्रभागतोधैर्विष्णुन्तोमसाविधेवते आदात्ते गोघ्नकृतपूर्षघ्ने क्षत्रीराय सुन्दपुष्मेते अस्तु रक्षा जलो अभिजते प्रोक्यथा दर्शं यच्छद्विरहा आह सुभिष्टुसङ्गत्वसंयुगानं मृगं न भीममुपहत्तमुग्रं मृडादिपुत्रेर्द्रस्तलानो अन्ते अस्तु निवकुन्दुसेना आह परिणो रुद्रस्य हेतृपुनग्वरित्रेषस्य मतिर्खायोः अवस्थिता भगवद्वस्तनश्वमेत्वश्लोकाय धनजाजलदया नीदुष्टपशिवतमशिवोरस्मनात्म परमेक्ष आयुधं दशाय कृत्युम्बधार आदपिनाकं विद्भदाकहि विकिरितविलोषनमस्मयस्वभगवः यास्ते सहस्रगं हेतजोऽन्यवस्मन्निवपन्वाः सहस्राणि सहस्रनाभाकुवोस्तव हेतजः सा सामीधानो भगवत्पराधीरामुखाकृतिः सहस्राणि सहस्रशोणेर्नारि भूम्यां तेषाकं सहस्रजोदने वृन्द्वाग्मति अस्मिन्महत्यर्णवेऽन्तरिक्षे भवाधि नीलग्रीवाश्रीकण्ठाश्रमाधाक्षमाद्राः नीलग्रीवाश्रीकण्ठादिवं रुद्रा उपस्थिताः ये वृक्षेषु चिन्ता नीलग्रीवाविलोहिताः ये भूतानामधिपतयो शिखासक्कपर्दिनः ये अन्येषु विद्यन्ति पात्रेषु रोदनानि ये पथाम्बतिरक्षितैनपदान्विदः ये तीर्थानि प्रतरन्तिरगावन्तोरिषङ्गिनः एतावन्तस्तभोजागं षष्ठदिशो रुद्राविस्थिरे तेषाकं सहस्रजोदरे वदन्वाग्मति नमो रुद्रेभ्यो जय पृथिव्यान्ये अन्तरिक्षे जय द्विजयशमन्वातो वृषभवस्तेभ्यो दशप्राति दशदक्षिणा दशप्रीतेभ्यो देतेभ्यो नमस्तेभ्यो विष्णोस्तरो ज्येष्ठं वोजम्भेरधामि हर नमः पार्वतीपतये हर हर महादेव ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात्
विष्णो भगवान् मे भगवत्रः अयं मे विष्णुहे एषदोदिकं शिवारवरदः एते सहस्रवयं वाचामृत्यो मृत्याजन्दवे तान् यज्ञस्य मालिनासुरपानवैनामहे मृत्यवे स्वाहा मृत्यवे स्वाहा ॐ नमो भगवते रुद्राय मृत्युर्मे पाहि सदाशिवो ॐ शान्तिः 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 महाभिषेकं समर्पयामि वस्त्रं समर्पयामि गोपीतं समर्पयामि आवरणं समर्पयामि गन्धपुष्पाक्षरां समर्पयामि नवपूजां करिष्ये ॐ वामायै नमः ॐ ज्येष्ठायै नमः ॐ रौद्रै नमः ॐ काल्यै नमः ॐ कलविकलिन्यै नमः ॐ बलविकलिन्यै नमः ॐ बलप्रबोधन्यै नमः मनोन्मन्यै नमः नवशक्तिपूजां समर्पयामि ॐ नमो भगवते सर्वभूतात्मने सकलगुणशक्तियुक्ताय योगाय योगपद्मपीठात्मने नमः सुवर्णपीठं कल्पयामि स्वात्मसमस्तवजं शुद्धं त्वामद्य परमेश्वर अरण्यामि वहव्याशं मूर्त्या वावाहयाम्यहम् ॐ भूर्भुवस्वरों सशक्तिसाङ्गसायुधसमाहर सपरिवार सर्वालङ्कारभूषित साम्बसदाशिवोत्तरेर्वं भूर्भुवस्वरों आवाहयामि आवाहितो भव स्मस्थापितो भव सन्निहितो भव सन्निरुद्धो भव अवङ्गितो भव प्रदीग्नो भव व्याप्तो भव स्पन्दनवृतो भव क्षमस्व सान्निध्यं कुरु ॐ तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् इदमर्घ्यमिदमर्घ्यं महादेवऋषि पङ्कश्चन्दः राजवरुद्रो देवता बिभ्रद्दोद्भिकुठारं मृगभजवरोस्प्रसन्दो महेशः नानालङ्कारदीप्तं सरसिधनरयो व्याघ्रधर्मात्मवासाः ध्येयो मुक्तापरागावृतसकलिता विप्रभः पञ्चवक्त्रः रक्षः कोटिनकोटिघटितुहिनरोच्चष्कलोत्तुङ्गगोलिः लं पृथिव्यात्मने वा गन्धमुप्यामि आकाशात्मने मा पुष्पमुप्यामि वायुवात्मने महादोहमुप्यामि धर्मवृतात्मने मा नैवेद्यमुप्यामि संसोमात्मने मा ताम्बूलं समर्पयामि गन्धार्घ्योपचारितं पूज्य सकलाराधनैस्वर्चितमस्तु द्वादशनापूजां करिष्ये ॐ महादेवाय नमः महेश्वराय नमः शङ्कराय नमः वृषभध्वजाय नमः कृत्तिवासने नमः कामाङ्कनाशनाय नमः देवदेवेशाय नमः श्रीकण्ठाय नमः हराय नमः पार्वतीपतये नमः रुद्राय नमः शिवाय नमः द्वादशनापूजां समर्पयामि वनस्पतिगतोत्पन्नो गन्धाढ्यो आग्नेयसर्वदेवानां रूपोऽयं प्रतिगृह्यतां रूपमाघ्रापयामि साध्यं त्रिवर्धयुक्तं वन्धेनायोषितं वजा दीपं ग्रहाणदेवेश त्रैलोक्यमिरावः दीपं दर्शयामि नैवेद्यार्थे ॐ विश्वामित्रर्षिः गायत्री छन्दस्विता देवता तत्सवितवरेण्यं योजोर्यात् ठं अमृती भव सत्यं वर्तेरपरिषञ्चामि महागणाधीश्वराय नमः श्रीसंवदाशरुद्राय नमः नैवेद्यार्थेयं नाजगुडञ्जन अलिखेर्खण्डञ्च महानैवेद्यं निवेदयामि तत्सदमस्तु अमृतो भस्मस्मृति स्वाहा ॐ प्राणाय स्वाहा ॐ अपानाय स्वाहा ॐ व्यानाय स्वाहा ॐ दानाय स्वाहा ॐ समानाय स्वाहा ॐ ब्रह्मणे स्वाहा कृपया विरक्षितां मध्ये मध्ये अमृतपानीयं समर्पयामि साम्बसदाशिवरुद्राय नमः महागणाधीश्वराय नमः समर्पिता नालिखेरखण्डञ्च नाजगुडञ्च महानैवेद्यं विसर्जयामि तृप्तिरस्तु अधिकपुण्यफलप्राप्त्यर्थे वेदोक्तमङ्गलनीराजने नियोगः ॐ सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवेनातिभवे भवस्वमां भवोद्भवाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय वक्रविकरणाय नमो बलविकरणाय नमो बला नमो बलप्रमथनाय नमः सर्वभूतगमनाय नमो मन्मनाय नमः घोरेभ्यो घोरेभ्यो घोरघोरेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्ते
शिवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पद आनशृण्वन्नोतिविश्रीर्धारणं श्रीविघ्नेश्वराय नमः। ॐ नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय सर्वेश्वराय सदाशिवाय शङ्कराय मृत्युञ्जयाय श्रीमन्महादेवाय नमः। राजाधिराजाय प्रसख्यसाखिने नमो भजं वै श्रवणाय कुम्भे मे कामकामाय मह्यं कामेश्वरो वै श्रवणो दधातु कुबेराय वै श्रवणाय महाराजाय नमः। पर्याप्त्यानन्दराजाय दुरवस्तोमोदिरात्रोत्तममहद्भवति सर्वस्याप्ति सर्वस्यरिद्धि सर्वमेव तेनाप्नोति सर्वं जगति यो वेदादो स्वरः प्रोक्तो वेदान्तेन प्रतिष्ठितः तस्य प्रगतरे तस्य परः स महेश्वरः। श्री सामसदाशिरुद्रावः महाग्राधीश्वर भावेदोत्तमन्द्रपुष्पाञ्जलिं व्यापि यानि कानि पापानि धर्मान्तर्गतानि जातानि तानि विनश्यन्ति प्रदक्षिणपदे पापोऽहं पापात्मा पापात्मा शिवाङ्कृपजादेव शरणागतवत्सल प्रदक्षिणमस्काराधिर्भोग्नारूढा समर्पयामि पश्चात् प्रसन्नपूजां करिष्ये। ॐ महादेवाय नमः महेश्वराय नमः शङ्कराय नमः वृषभध्वजाय नमः कृत्तिवासने नमः कामाङ्गनासनाय नमः देवदेवेशाय नमः श्रीकण्ठाय नमः हराय नमः पार्वतीपतये नमः रुद्राय नमः शिवाय नमः प्रसन्नपूजां समर्पयामि प्रसन्नार्घ्यं समर्पयामि। सुमुखाय नमः एकदन्ताय नमः कपिलाय नमः गजकण्डकाय नमः लम्बोदराय नमः विकटाय नमः विघ्नराजाय नमः गणाधिपाय नमः धूम्रकेतवे नमः गणाध्यक्षाय नमः भालचन्द्राय नमः गजाननाय नमः महागणपतये नमः प्रसन्नपूजां समर्पयामि प्रसन्नार्घ्यं समर्पयामि। यस्य स्मृत्यादनामोक्त्या पूजायज्ञक्रियादिषु न्यूनं सम्पूर्णतां याति सद्यो वन्देतमच्युताम्। अनेन इतः पूर्वं प्राणबुद्धिदेहधर्माधिकारतः व्याघ्रस्वप्नस्वरूपव्यवस्थासु मनसा वाचा कर्मणास्ताभ्यां पद्भ्यामुदरेण शिष्टाय श्रुतं यत्कृतं यद्दत्तं यदुक्तं यदाचरितं तत्सर्वं ब्रह्मार्पणं भवतु। कायेन वाचा प्रसेन्द्रजीवाभ्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै सदाशिवाय समर्पयामि। अनेन मङ्गलशिवाराधनकर्मणा श्रीपरमेश्वरप्रियतां तत्सद्ब्रह्मार्पणमस्तु। स्वस्ति श्रद्धां मेधां यशःप्रज्ञां विद्यां बुद्धिं श्रियं बलम् आयुष्यं धीरमारोग्यं देहि मे परमेश्वर। ॐ इडादेवहोर्मनुर्यज्ञनेर्बृहस्पतिरुक्था मदानिषगं षड्विश्वे देवासु उक्तवाचः पृथिवीमातर्पामाहिं सेर्मधुमनिष्ये मधुजनिष्ये मधुवक्ष्यामि मधुवदिष्यामि मधुमतीं देवेभ्यो वाचमुद्यासकं शुश्रूषेण्या मनुष्येभ्यस्तं मा देवा अवन्तु शोभायै पितरोनुवदन्तु। ॐ शान्तिः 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 हरिः ॐ।